श्री राधाष्टकम भगवान निम्बार्क महामुनिंदଙ୍କ ଦ୍ୱାରା ଲିଖିତ ଏହି ସ୍ତୋତ୍ର ବ୍ରଜରାଜେଶ୍ୱରୀ ରାଧାରାଣୀଙ୍କ ପ୍ରଶଂସା କରାଯାଇଛି। ଯେଉଁ ସାଧକ ଭଗବତୀ ରାଧାଙ୍କ ଏହି ଅଷ୍ଟଶ୍ଲୋକୀ ସ୍ତୋତ୍ର ପାଠ କରନ୍ତି, ସେ ସାଧକ ଶ୍ରୀକୃଷ୍ଣ ଧାମ ବୃନ୍ଦାବନରେ ଯୁଗଳ ସରକାରଙ୍କ ସେବାର ପୁଣ୍ୟ ପ୍ରାପ୍ତ କରି ସଖୀ ଭାବକୁ ପ୍ରାପ୍ତ କରନ୍ତି। नमस्ते श्रिये राधिकायै परायै, नमस्ते नमस्ते मुकुन्द प्रियायै, सदानन्दरूपे प्रसीद त्वमन्तं, प्रकाशे स्फुरन्ति मुकुन्देन सार्धम्। स्ववासोपहारं यशोदासुतं वा स्वदध्यादिचौरं समाराधयन्तीं, स्वदामोदरे या ववन्दासुनिभ्या प्रपद्ये दामोदर प्रेयसीताम्। दुराराध्यमाराध्य कृष्णं वसेतं महाप्रेमपूरेण राधाविधावु, स्वयं नाम कीर्त्या हरो प्रेम यच्छत् प्रपन्नाय मे कृष्णरूपे समक्षम्। मुकुन्दस्त्वया प्रेमडोरेण बद्ध पतङ्गो यथा त्वामनुभ्राम्यमाण उपक्रीडयन् हार्दमेवानुगच्छन्, कृपा वर्तते कारयातो महिष्ठिम्। व्रजन्ती स्ववृन्दावने नित्यकालं मुकुन्देन साकं विधायाङ्कमालम्, समामोक्ष्यमाणानुकम्पाकटाक्षे श्रियं चिन्तये सच्चिदानन्दरूपाम्। मुकुन्दानुरागेण रोमाञ्चिताङ्गे रहं व्याप्यमानं तनुस्वेदबिन्दुम्, महाहार्दगुष्ट्या कृपापाङ्गदृष्ट्या समालोकयन्तीं कदा मां विचक्षे। पदाङ्कावलोके महालालसौधं मुकुन्द करोति स्वयं ध्येयपादम्। पदं राधिके ते सदा दर्शयान्तं हृदिस्थं नमन्तं करे द्रोचिसंमा, सदा राधिका नाम जिह्वाग्रतस्य सदा राधिका रूपमक्षाग्रहास्ताम्। श्रुतो राधिका कीर्तिरन्तः स्वभावे गुणा राधिकाया श्रिया एतदीये। इदं त्वष्टकं राधिकाया प्रियाया पठेयु सदैवं हि दामोदरस्य। सुतिष्ठन्ति वृन्दावने कृष्णधाम्नि सखीमूर्तयो युग्मसेवानुकूले। नमस्ते श्रिये राधिकायै परायै, नमस्ते नमस्ते मुकुन्द प्रियायै, सदानन्दरूपे प्रसीद त्वमन्त प्रकाशे स्फुरन्ति मुकुन्देन सार्धम्। स्ववासापहारं यशोदा सुतं वा स्वदध्यादिचौरं समाराधयन्तीम्। स्वदामोदरे याववन्दाशुनिभ्या प्रपद्येनु दामोदर प्रेयसीताम्। दुराराध्यमाराध्य कृष्णं वसेतं महाप्रेमपूरेण राधाविदाभू। स्वयं नाम कीर्त्या हरो प्रेम यच्छत् प्रपन्नाय मे कृष्णरूपे समक्षम्। मुकुन्दस्त्वया प्रेमडोरेण वत्थ पतङ्गो यथा त्वामनुभ्राम्यमाणा। उपक्रीडयन् हार्दमेवानुगच्छन् कृपा वर्तते कारयतो महिष्ठिम्। व्रजन्तीष्व वृन्दावने नित्यकालं मुकुन्देन साकं विधायङ्कमालम्। क्षमामोक्षमाणानुकम्पाकटाक्षे श्रियं चिन्तये सच्चिदानन्दरूपम्। मुकुन्दानुरागेण रोमाञ्चिताङ्गे रहं व्याप्यमानातनुषेदबिन्दुम्। महाहार्दवृष्ट्या कृपापाङ्गदृष्ट्या समालोकयन्ती कदा मां विचक्षे। यदावङ्कलोके महालालसोऽहं मुकुन्दः करोति स्वयं देयपाद। पदं राधिके ते सदा दर्शयान्त हृदिस्थं नमन्तिं करोद्रचिसंमा। सदा राधिकानां जिह्वाकृतस्यात् सदा राधिकारूपमख्याग्रहास्तां। श्रुतो राधिका कीर्तिरन्तस्वभावे गुणाराधिकाया श्रियायेतदे। इदं त्वष्टकं राधिकाया प्रियाया पठेयु सदैवं हि दामोदरस्य। सुतिष्ठन्ति वृन्दावने कृष्णधाम्नि सखीमूर्तयो जुग्मसेवानुकूला। सुतिष्ठन्ति वृन्दावने कृष्णधाम्नि सखी चिन्तयन्ति युग्मसेवानुकूला। इति श्री निम्बार्काचार्य विरचितं श्रीराधाष्टकं सम्पूर्णम्।